पूर्वं एकावली नामकः अलङ्कारः विचारितः। अद्य अलङ्कारद्वयं प्रतिपादयितुम् अभीष्टं वर्तते। तत्र प्रथमः अलङ्कारः अस्ति स्मरणम्। द्वितीयः अलङ्कारः वर्तते भ्रान्तिमान्। तत्र स्मरणालङ्कारस्य लक्षणं काव्यप्रकाशे उक्तं। यथानुभवम् अर्थस्य दृष्टे तत्सदृशे स्मृतिः। स्मृतिः स्मरणम् उच्यते। स्मृतिः या वर्तते सा स्मरणालङ्कारः उच्यते। स्मृतिः कीदृशी भवति तस्याः स्वरूपम् उच्यते यथानुभवम्। अनुभवम् अनतिक्रम्य स्मृतिः भवति। यथानुभवन् इति पदेन प्रतिपाद्यते यत् अनुभवः स्मृतेः कारणं वर्तते। अनुभवेन स्मृतिः भवति। यादृशस्य अर्थस्य अनुभवः भवति तादृशी स्मृतिः भवति। अनुभवजन्यत्वं स्मृतौ वर्तते। स्मृतिः अनुभवजन्या भवति, किन्तु अनुभवः साक्षात् एव स्मृतेः कारणं न भवति। यदि अनुभवः साक्षात् स्मृतेः कारणं भवेत् तदा अन्यमनस्कतया दृष्टानि यानि अनुभूतानि यानि त्रिणादीनि सन्ति तेषां त्रिणादीनामपि अनुभवेन स्मृतिः स्यात्। कश्चित् ग्रामं गच्छति, पथि तृणमपि स्पृशति, तर्हि तृणस्यापि अनुभवः तत्र जातः, किन्तु तृणस्य स्मृतिः पश्चात् न भवति। यतोहि तृणस्य स्पर्शः अनुभवः अन्यमनस्कतया कृतः। तत्र मनः संयोगः तादृशः न आसीत्। अतः अनुभवमात्रस्य स्मृतिं प्रति कारणता नास्ति। उपेक्षया त्रिणादेः दर्शनात् स्मृतिः न भवति। तर्हि उच्यते येन अनुभवेन संस्कारः जन्यते सोऽनुभवः स्मृतिं प्रति कारणं भवति। एवं अनुभवः संस्कारद्वारा स्मृतिं जनयति। अतएव उपेक्षया त्रिणादेः दर्शनात्
संस्कारः न जायते। तो यथा अनुभवः तथैव स्मृतिः भवति। तो अनुभवः संस्कारद्वारा स्मृतेः कारणं भवति। किंतु संस्कार मात्रम एव स्मृतेः कारणं न भवति, अपितु संस्कारस्य उद्बोधकः अपेक्षितः भवति। संस्कारस्य उद्बोधः यावत् न भवति तावत् स्मृतिः न भवति। संस्कारस्य उद्बोधकाः अनेके पदार्थाः भवन्ति। यथा घटपदस्य घटे शक्तिग्रहजन्यः संस्कारः यस्मिन् भवति, स घटशब्दश्रवणेन घटरूपं पदार्थं स्मरति। एकस्य सम्बन्धिनः ज्ञानम् अन्यस्य सम्बन्धिनः स्मरणं जनयति। अत्र उद्बोधकं यत्र सदृशं वस्तु भवति, तो सदृशस्य वस्तुनः ज्ञानेन जन्याजा भवति स्मृतिः। सा एव स्मृतिः स्मरणालंकारत्वेन अलंकार शास्त्रे गण्यते। यथा कमलस्य दर्शनेन मुखस्य स्मृतिः भवति, चंद्रस्य दर्शनेन मुखस्य स्मृतिः भवति। तो मुखस्य सदृशः वर्तते चंद्रः, तत्सदृश पदार्थस्य दर्शनेन सदृश पदार्थ भवति। एवं यस्यां स्मृतौ उद्बोधकं सदृश वस्तु भवति, उद्बोधकः संस्कारस्य प्रबोधकः सदृशः वस्तु सदृशः पदार्थः भवति, तत्रैव स्मरणालंकारः स्वीक्रियते। एतदेव कारिकायाम् उक्तम् कि तत्सदृशे तेन पदार्थेन सदृशे दृष्टे सति ज्ञाते सति अर्थस्य यथानुभवम् या स्मृतिः भवति, सा स्मृतिः स्मरणालंकारः उच्यते। सदृश पदार्थ भिन्नं वस्तु यत्र उद्बोधकं भवति तत्र स्मृतिस्तु भवति, किंतु सा स्मृतिः व्यभिचारी भाव रूपेण गण्यते। सा स्मृतिः अलंकारत्वेन न गण्यते। स्मृतेः अलंकारत्वे कारणं वर्तते संस्कार प्रबोधकः सदृश पदार्थः। सादृश्य ज्ञानादेव सदृश पदार्थ ज्ञानादेव उद्बुद्धः
यह संस्कारः स्मृतिं जनयति अथवा यह अनुभवः सदृश पदार्थ प्रबुद्ध संस्कार द्वारा स्मृतिं जनयति, तादृशी स्मृति एव अलंकारः। तो यथानुभवम् अर्थस्य दृष्टे तत्सदृशे दृष्टे सति स्मृति स्मरणम्। वृत्तौ लिख्यते यह पदार्थः केनचित् आकारेण नियतः। यह कश्चित् पदार्थः पूर्वं येन आकारेण येन धर्मेण यत् प्रकारत्वेन नियतः अर्थात पूर्वं निर्धारितः निश्चितः यदा कदाचित् अनुभूतः अभवत् स एव पदार्थः कालांतरे स्मर्यते। यत स्मर्यते तत् स्मृतिः स्मरणम् एव स्मरणालंकारः अस्ति। तो कालांतरे स पदार्थः स्मर्यते कदा, तो तत्समाने वस्तुनि दृष्टे सति तस्य पदार्थस्य समानं यत् वस्तु वर्तते, समानः पदार्थः यः वर्तते तस्मिन् दृष्टे सति। तर्हि समान पदार्थ ज्ञानं किं करोति? स्मृति प्रतिबोधाधायकं भवति। स्मृति प्रतिबोधाधायिनी स्मृतेः अनुकूलः स्मरणस्य अनुकूलः यः वर्तते प्रतिबोधः। प्रतिबोधः अर्थात संस्कारस्य उद्बोधः। तदा धायिनी तस्य संस्कारोद्बोधस्य आधायिनी जनके तत्सदृशे वस्तुनि दृष्टे सति जायमाना स्मृतिः अलंकारः स्मरणनामकः अलंकारः भवति। एवं निष्कर्ष रूपेण वक्तुं शक्यते सदृश पदार्थस्य ज्ञानेन प्रबुद्धः यः भवति संस्कारः, तेन संस्कारेण यथानुभवं जन्यमाना स्मृतिः स्मरणालंकारः वर्तते। यत्र संस्कारस्य प्रबोधकः सदृशः पदार्थः भवति। अनुभवेन जन्यः यः संस्कारः तस्य संस्कारस्य प्रबोधः यदा सदृशस्य वस्तुनः ज्ञानेन भवति तदा स्मृतिः जायते। सा स्मृतिः स्मरणं वर्तते। तत्रापि अलंकारस्य प्रसंगः अस्ति। अतः स्मृत्याः चमत्कारित्वम् इति विशेषणं स्वयमेव प्राप्तम्। तेन भवति अनुभवाकारा सदृश ज्ञानोद्बुद्ध संस्कार जन्या चमत्कारिणी स्मृति
स्मरणं वर्तते तत्र उदाहरणं दीयते। स्मृतिः अपि द्विधा भवति। एका स्मृति सा भवति या अस्मिन् जन्मनि कस्यचित् पदार्थस्य अनुभवेन जन्यः यः संस्कारः तेन भवति। अस्मिन् जन्मनि अनुभूतः यः पदार्थः तस्य पदार्थस्य उद्बुद्ध संस्कार द्वारा स्मरणं यत् वर्तते तत् एकं वर्तते। अर्थात यह जन्मनि अस्मिन्नेव शरीरे अनुभूतस्य पदार्थस्य स्मृतिः। अपरा स्मृति वर्तते द्वितीया, यस्याः विषयः स पदार्थः भवति यह अस्मिन् जन्मनि न अनुभूतः भवति, जन्मान्तरे अनुभूतः भवति। एवं जन्मान्तरे अनुभूतस्य पदार्थस्य अस्मिन् जन्मनि या स्मृतिः सा द्वितीया भवति। एवं ऐहिक पदार्थ स्मरणम् एवं पारलौकिक पदार्थ स्मरणम् परस्मिन् लोके परस्मिन् शरीरे अनुभूतस्य पदार्थस्य स्मरणम् इति द्विधा स्मृतिः भवति। तत्र प्रथमा स्मृतिः उच्यते। तत्र शिशुपालवधे वर्णितम् अस्ति। जलक्रीडायाः वर्णनम् अस्ति। अप्सरसः जलक्रीडां कुर्वन्ति। सुरनार्यः जले क्रीडन्ति, तरन्ति, परस्परं प्रति जलं प्रक्षिपन्ति एवं विविधाः जलक्रीडाः कुर्वन्ति। श्लोकः अस्ति निम्ननाभिकुहरेषु यदम्भः प्लावितं चलदृशां लहरीभिः तद्भवैः कुहुरुतैः सुरनार्यः स्मारिताः सुरत कंठरुतानाम्। सुर नार्यः सुराणां स्त्रियः अर्थात अप्सरसः याः सन्ति ताः स्मारिताः भवन्ति। अप्सरसः जले क्रीडन्ति। तासां निम्नः यः वर्तते नाभिः, गंभीरः गर्तवान् यह वर्तते नाभि। तो नाभि एव कुहरम वर्तते, छिद्रम। तो निम्नानि यानि सन्ति गभीरानि यानि सन्ति नाभि कुहराणि तेषु नाभि कुहरेषु सुरांगनानां नाभिषु जलम प्रविशति। अधिक गर्तस्थाने यदा जलम प्रविशति तदा जलम भ्रमति, ततः कश्चन शब्द विशेषः जन्यते। एवं
नाभिकुहरेषु जलप्रवेशेन यः शब्दविशेषः भवति तस्य शब्दविशेषस्य ज्ञानेन सुरनार्यः सुरतकण्ठरुतानि स्मरन्ति। सुरतकाले अधिकः यदा आनन्दः आगच्छति स्त्रियः अधिकानन्दमग्ना भवन्ति तदा तासां कण्ठात् एकः मधुरः शब्दः उत्पद्यते यस्य उल्लेखः पंडितराजेनापि एकस्मिन् श्लोके कृतः अस्ति। जवनी रमणी विपदः शमनी इत्यादि ऊहि ऊहि बचो मृत पूर्णमुखी। तो ऊहि ऊहि इत्यादि आनंदवशात् कश्चन शब्दः भवति एतत् अनुभूयते एव यदा अधिकं शैत्यं बाधते तदा मुखात् सीसी इति शब्दः निःसरति। निम्ननाभिषु जलं यत् वर्तते तेन जलेन तादृशः शब्दः उत्पन्नः तस्य शब्दस्य ज्ञानेन सुरनार्यः स्मृतवत्यः यत् अस्माभिः सुरतकाले कंठेन यानि ऋतानि ये शब्दाः क्रियन्ते ते शब्दाः इव एते सन्ति। निम्ननाभिकुहर प्रविष्ट जलजन्य कुहु कुहु इति शब्दस्य ज्ञानेन सुरनारीषु सुरतकालिक कंठरुतस्य स्मरणम् अत्र वर्णितम्। कथितं वर्तते कि लहरीभिः तरंगैः चलदृशां चलाः दृशः यासां तासां चलदृशां यासां सुरसुंदरीनां निम्ननाभि कुहरेषु यत अंभः यद जलम प्लावितम संचारितम जत जलम तद्भवैः कुहुरुतैः तस्मात् जलात् ये भवन्ति तैः तद्भवैः तज्जलोत्पन्नैः कुहरुतैः कुह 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 इति यत् ऋतं वर्तते यानि ऋतानि वर्तन्ते शब्दाः सन्ति तैः कुहुरुतैः सुरनार्यः सुरतकण्ठरुतानां सुरतकाले कंठस्य यानि ऋतानि सुरतकाले रतिकूजितानि यानि सन्ति तेषां रतिकूजितानां स्मारिताः मने सुरतकण्ठ ऋतानि स्मारितानि अभवन्। सुरतकण्ठ ऋतानां स्मारिताः अत्र अधिगर्थदेशां कर्मणि इत्यनेन षष्ठी वर्तते कर्मणि। सुरतकण्ठ ऋतानि स्मारितानि इति भावः। जलक्रीडां कुर्वाणानां
सूरनारीणां निम्ननाभिकुहरेषु यत् जलं प्रविष्टं भवति तेन जलेन उत्पन्नाः भवन्ति कुह कुह इति शब्दाः उत्पद्यन्ते कुह कुह इति ऋतानि एतेषां कुहऋतानां ज्ञानेन सुरतऋतानां स्मरणं सुरनारीषु जायते इति वर्णितम्। अत्र सुरतकाले सुरतकाले यानि ऋतानि ये आनन्दजन्याः शब्दाः तेषाम् अनुभवः सुरनारीषु जातः। तेन अनुभवेन संस्कारः जातः। यदा सुरनार्यः जलक्रीडाकरणात् प्राक् कदाचित् सुरतक्रीडां कृतवत्यः सुरतकाले सुरतऋतानि कृतवत्यः सुरतऋतानां श्रवणं ताभिः कृतम्। स्वकण्ठजनित सुरत शब्दानां श्रावण प्रत्यक्षं पूर्वं सुरनारीषु जातम् अनुभवः जातः। तेन सुरत शब्दानां सुरतऋतानां संस्कारः जातः। स संस्कारः सुरनारीषु वर्तते। किंतु अद्य जलक्रीडा प्रसंगे प्रविष्टं यत् निम्ननाभिकुहरेषु निम्ननाभिगर्तेषु प्रविष्टं यत् जलं तेन जलेन जायमानानि कुहऋतानि अर्थात कुह कुह इति ये शब्दाः सन्ति ते शब्दाः सुरत ऋतैः सदृशाः सन्ति। एवं सदृशानां निम्ननाभिकुहर प्रविष्ट जलजन्यानां कुहऋतानां श्रवणेन ज्ञानेन सुरत कालिक कंठ ऋतानुभव जन्यः यः वर्तते संस्कारः स संस्कारः प्रबुद्धः एवं संस्कार प्रबोधे सति सुरत कंठ ऋतानां स्मरणं सुरनारीषु भवति इति अत्र प्रतिपादितं। सुरत कंठ ऋतानुभव प्रयोज्याया स्मृति वर्तते संस्कार द्वारा जन्याया स्मृति वर्तते। तत्र संस्कारस्य प्रबोधकः अत्र वर्तते। नाभिकुहरेषु प्रविष्टेन जलेन जन्यः कुह शब्दः एवं तत्सदृशे वस्तुनि दृष्टे तर्हि पूर्वानुभूत सुरत कंठ ऋत सदृशे कंठरुत शब्दे दृष्टे सति अर्थात अनुभूते ज्ञाते सति यथानुभवम पूर्वानुभववदेव
सुरतकण्ठरुतानां या स्मृतिः सा स्मरणालंकारः वर्तते। सुरतकण्ठरुतानाम् अनुभवः अस्मिन्नेव जन्मनि अस्मिन्नेव शरीरे सुरनारीभिः कृतः। एवं यह जन्मनि अनुभूतानां सुरतकालिक कंठ मधुर शब्दानां स्मरणम् अत्र वर्णितम्। द्वितीयम् उदाहरणं दीयते। तत्र प्राकृतगाथा अस्ति। संस्कृतच्छाया वर्तते करयुग गृहीत यशोदास्तन मुख निवेशिताधर पुटस्य संस्मृत पांचजन्यस्य नमत कृष्णस्य रोमांचम्। अत्र कविना प्रतिपाद्यते यत् कृष्णस्य रोमांचं नमत। कृष्णस्य रोमांचः यः वर्तते, पुलकः वर्तते, तम रोमांचम हे भक्ताः यूयं नमत प्रणमत। कीदृशस्य कृष्णस्य तर्हि उच्यते संस्मृत पांचजन्यस्य। संस्मृतः पांचजन्यः पांचजन्य नामकः शंख विशेषः येन तादृशस्य कृष्णस्य रोमांचम नमत। पुनः कीदृशस्य करयुग गृहीत यशोदास्तन मुख निवेशिताधर पुटस्य। करयोः हस्तयोः यत् युगं वर्तते, युगलं तेन गृहीतः यः वर्तते यशोदायाः स्तनः, तस्य स्तनस्य मुखे विनिवेशितः प्रवेशितः वर्तते अथवा विनिवेशितं प्रवेशितं वर्तते अधरपुटं ओष्ठयुगलम्। येन तस्य भगवान् कृष्णः स्वमातुः यशोदायाः स्तनं पिबति। स्तनस्य मुखे अग्रभागे स्वकीयम् अधरपुटं स निवेशयति। तदनन्तरं कृष्णेन पांचजन्य शंखस्य स्मृतिः क्रियते। पांचजन्यः शंखः स्मर्यते। पांचजन्य शंख स्मरणेन भगवती रोमांचः समुद्भूतः। रोमांचस्य कारणं वर्तते वीररसाविर्भावः। उत्साहः वीररसस्य आविर्भावः भगवती जातः। यतो हि युद्धकाले पांचजन्यं सधमति वादयति, ततः युद्धं भवति। पांचजन्यस्य उद्घोषः युद्धारंभः भवति। अतः रोमांचः जातः वीररसस्य प्रादुर्भावात्। तर्हि एतादृशम् अस्य रोमांचं नमत। अत्र
भगवतः मानवं जन्म वर्तते स वसुदेव पुत्रत्वेन यशोदा पुत्रत्वेन अत्र गृहीतान्य शरीरः अस्ति। पांचजन्यं तु यदा विष्णुस्वरूपः भवति तदा स धारयति। अस्मिन् शरीरे तु वंशीम् एव धारयति, वेणुः एव प्रसिद्धः वर्तते। तर्हि एतत् शरीरात् पूर्वम् अर्थात् जन्मान्तरे विष्णुदशायां यः वर्तते पांचजन्यः शंखः, पांचजन्यः यः अनुभूतः तस्य स्मृतिः अस्मिन् जन्मनि भगवती कृष्णे जायते। तत्र पांचजन्यानुभवजन्यः यः वर्तते संस्कारः, तस्य संस्कारस्य प्रबोधकः यत्र वर्तते यशोदायाः स्तनः। यशोदायाः स्तनः शंख इव अस्ति। तो यथा पूर्वं भगवान् पांचजन्यस्य मुखे स्वाधरपुटं प्रवेशयति स्म, तथैव अत्र यशोदास्तनमुखे स्वाधरपुटं प्रवेशितवान्। एवं पांचजन्य शंख सदृश यशोदास्तनमुख दर्शनेन, यशोदास्तन दर्शनेन पांचजन्यानुभव जन्यः संस्कारः प्रबुद्धः। अतः पूर्वानुभूतस्य जन्मांतरे शरीरांतरे अनुभूतस्य चतुर्भुज शरीरे अनुभूतस्य पांचजन्यस्य अत्र स्मृतिः वर्णिता अस्ति। एवं अत्र जन्मांतरीयस्य पांचजन्यस्य स्मृतिः वर्णिता अस्ति। तत्र जन्मांतरीयस्य पांचजन्यस्य अनुभवेन जन्यः यः वर्तते संस्कारः भगवती कृष्णे, तस्य प्रबोधकः वर्तते यशोदायाः स्तनः। यशोदास्तनमुखं वा प्रबोधकं वर्तते। मुख विशिष्टम अग्रभाग विशिष्टः यः स्तनः स शंखाकारः अस्ति। एवं शंख सदृशः यः वर्तते यशोदास्तनः, तस्य ज्ञानेन भगवती जन्मांतरीयस्य पांचजन्यस्य स्मृतिः अत्र वर्णिता। एवं स्मरणालंकारः द्विविधः भवति। क्वचित् कविभिः इह जन्मनि पूर्वमनुभूतस्य पदार्थस्य स्मृतिः वर्ण्यते, क्वचिच्च जन्मांतरे अनुभूतस्य पदार्थस्य स्मृतिः अनेकत्र वर्ण्यते। एवं स्मरणालंकारे एतद् विशेष रूपेण ज्ञातव्यं भवति यत् संस्कारस्य प्रबोधः यदा सदृश वस्तु ज्ञानेन भवेत् तदैव तत्र अलंकारता भवति। अन्यथा रथस्य दर्शनेन
यदा राज्ञः स्मरणं भवति तदा तत्र स्मरणं तु भवति। रथः यः वर्तते सम्बन्धी राजसम्बन्धी तस्य ज्ञानेन पूर्वानुभूतस्य राज्ञः संस्कारः प्रबुद्धः भवति, स्मरणं च भवति। किन्तु रथस्य राज्ञा सह सादृश्यं नास्ति, तुल्यत्वं नास्ति। अतः रथज्ञान प्रबुद्ध पूर्वानुभूत राजसंस्कारजन्य स्मृति अलंकारत्वेन न गण्यते। एतादृशी स्मृति व्यभिचारी भावेषु गण्यते। तत्रापि एतादृशी स्मृति यदा वाच्यापेक्षया प्रधान रूपेण भवति तदा स्मृति ध्वनि भवति। यदि स्मृति स्मरामि इत्यादि शब्देन स्मृति यदि उच्यते तदा व्यभिचारी भाव रूपा भवति। रथ दर्शनेन राजानं स्मरामि इति उच्यते तदा स्मृति व्यभिचारिणी भवति, ध्वनित्वम् अपि न भवति स्वशब्दवाच्यत्वात्। स्मरणालंकारानन्तरं भ्रांतिमान अलंकारः वर्तते। भ्रांतिः अस्ति अस्मिन् इति भ्रांतिमान इति अन्वर्था संज्ञा वर्तते। तत्र लक्षणम् उच्यते भ्रांतिमान अन्य संवित तत्तुल्य दर्शने। अत्र अन्य संवित अन्यस्य अप्राकरणिकस्य पदार्थस्य संवित ज्ञानम् यत् वर्तते तो सा अन्य संवित एव भ्रांतिमान अलंकारः अस्ति। कदा भवति तत्तुल्य दर्शने। अत्र तत् इति पदेन तत् इति पदेन अप्राकरणिकस्य ग्रहणम् अस्ति। अप्राकरणिकस्य या तेन अप्राकरणिकेन तुल्यं यत् वस्तु भवति, तुल्यः यः पदार्थः भवति। अप्राकरणिकेन तुल्यस्य पदार्थस्य अर्थात अप्राकरणिकेन तुल्यः पदार्थः प्राकरणिकं भवति, प्रस्तुतं भवति। एवं अस्यां कारिकायां प्रयुक्तेन तत् इति पदेन अप्रस्तुतस्य अप्राकरणिकस्य ग्रहणम् अस्ति। तो तस्य तुल्यस्य दर्शने अप्राकरणिकस्य पदार्थस्य तुल्यः यः पदार्थः वर्तते अर्थात प्राकरणिकः वर्तते, तस्य दर्शने सति अन्यस्य संवित् अर्थात अप्राकरणिकस्य यत् ज्ञानं वर्तते तदेव भ्रांतिः या वर्तते सा भ्रांतिमान अलंकारः भवति। एवं अत्र प्रयुक्तः यः अन्य शब्दः, यः तच्छब्दः स अप्राकरणिकस्य बोधकः भवति।
यथा लोके दृश्यते चक्षुषा सन्निकृष्टा संबद्धा रज्जुः भवति, सा रज्जुः नेत्राभ्यां तत्र दृश्यते किंतु अंधकारः वर्तते। तो रज्जुः वर्तते प्राकर्णिकी, प्रस्तुता अस्ति। सा रज्जुः तत्तुल्या भवति। तत् इति अप्राकर्णिकं ग्राह्यं। तो अप्राकर्णिकः वर्तते सर्पः, वस्तुतः तत्र सर्पः न भवति। तो सर्पेण तुल्या या वर्तते रज्जुः, तस्याः यदा दर्शनं भवति, चक्षुषा साक्षात्कारः भवति, तदा यदि अन्यस्य संबित भवेत्, अर्थात सर्पस्य यदि संबित भवेत्, तदा सा संबित भ्रांति ही उच्यते। तादृशी भ्रांति ही यस्यां भवति सा यस्मिन् भवति सोऽलङ्कारः भ्रान्तिमान्। अतस्मिन् तद्बुद्धिः भ्रांति ही भवति, और तस्मिन् सर्प भिन्ने पदार्थे, रज्जु रूपे पदार्थे तस्य सर्पस्य बुद्धि भ्रांति उच्यते। भ्रांति ही निश्चयात्मकं ज्ञानं भवति, किंतु संशयः संदेहः भवति। तो संदेहालंकारे संशयात्मकं ज्ञानं भवति। अत्र भ्रांतिमति निश्चयात्मकं किंतु अप्रमात्मकं ज्ञानं भवति। तर्हि फलितः अर्थः जातः यत् अप्रकृतेन तुल्यस्य दर्शने सति अप्रस्तुतस्य तत्र या संवित् यत् ज्ञानं सा भ्रांतिः। एतादृशी भ्रांति यत्र भवति अलंकारे स भ्रांतिमान्। एतदेव उच्यते तदिति अन्यत् अप्राकर्णिकं निर्दिश्यते तेन समानम्, अर्थात् इह तेन समानं तत्तुल्यं प्राकर्णिकम् आश्रीयते। तस्य तथाविधस्य दृष्टौ सत्यां, तस्य मने प्राकर्णिकस्य तथाविधस्य अर्थात् अप्राकर्णिक सदृशस्य तस्य दृष्टौ सत्यां ज्ञाने सति यत् अप्राकर्णिकतया संवेदनं भवति स भ्रांतिमान्। तद् ज्ञानम् एव भ्रांतिमान् वर्तते। इदं ज्ञानं विषयता संबंधेन अर्थे तिष्ठति, अतः अर्थालंकारत्वम्। एवं संशयोत्प्रेक्षा भ्रांतिमताम् अलंकाराणां ज्ञान रूपत्वेन विषयतया अर्थे वर्तमानत्वात् अर्थालंकारत्वं भवति। तत्र उदाहरणं दीयते। कपाले मार्जारः पयइति करान् लेढि शशिनः तरुच्छिद्रप्रोतान् विषमिति करी संकलयति रतान्ते तल्पस्थान् हरति वनिताप्यंशुकमिति प्रभामत्तश्चन्द्रो जगदिदमहो विप्लवयति। अत्र शरत् पूर्णिमायाः वर्णनं वर्तते।
प्रभामत्तः चन्द्रः। एतादृशी प्रभा वर्तते समुज्ज्वला येन चन्द्रः मत्तः जातः, गर्वेण उन्मत्तः अस्ति। यथा मद्येन कश्चित् मत्तः भवति तदा तथा अयं चन्द्रः प्रभया मत्तः वर्तते। तब प्रभामत्तः अयं चन्द्रः अर्थात अत्युज्ज्वल प्रभावान अयं चन्द्रः समस्तम इदं जगत् विप्लवयति, भ्रमयति, विपरीत ज्ञानं जनयति, भ्रमं जनयति इति अर्थः। उज्ज्वलतमः एष चन्द्रः, गर्वितः एष चन्द्रः समस्तं जगत् भ्रमयति, समस्ते जगति भ्रमम् उत्पादयति। यतो हि कपाले शिरसः अस्थि यत् वर्तते तत्र शिरोस्थनि अथवा घटादीनां शकलं यत् वर्तते, स्फुटितः यः घटः वर्तते त घटादीनां शकले चन्द्रस्य किरणाः पतन्ति। मार्जारस्य बिडालस्य भ्रमः भवति कि अयम् इदं वर्तते पयः दुग्धम्। अतः मार्जारः यः वर्तते बिडालः सः पय इति बुद्ध्या चन्द्रकिरणेषु पय इति बुद्ध्या कपाले शशिनः करान् लेढि, शशिनः करान् शशिनः किरणान् लेढि आस्वादयति। घटकपाल प्रविष्ट चन्द्रकिरणान् दुग्धं मत्वा कि इदं दुग्धं मया अधिकं लब्धम् इति कपाले आस्वादं करोति। तो कपाले मार्जारः कपाले पय इति बुद्ध्या शशिनः करान् लेढि। एवं करी यः वर्तते गजः स किं करोति? वने सघनाः तरवः सन्ति, तत्र तरूणां मध्ये छिद्रं यत् वर्तते तैः छिद्रैः प्रविष्टाः ये भवन्ति शशिनः कराः, दीर्घदीर्घाः कराः, शुभ्रशुभ्रवर्णाः कराः, तान् गजः जानाति इदं विषं वर्तते, मृणालदण्डः अस्ति इति बुद्ध्या स करी यः अस्ति स मृणाल भ्रान्त्या स्वशुण्डादण्डेन संकलयति, संकलयितुम् इच्छति कि अद्य महत् सौभाग्यं, बहूनि विषानि, बहूनि मृणालानि, बहवः कमलनालाः मया प्राप्ताः, भक्षयिष्यामि इति तरुच्छिद्रप्रोतान् तरूणां छिद्रेषु प्रोतान् प्रविष्टान् शशिनः करान् करी यः वर्तते स विषबुद्ध्या संकलयति, संगृह्णाति। पुनः कान्ताया वर्तते तस्याः रात्रौ सुरतकाले वस्त्रम् इतस्ततः जातं, तो जालमार्गेण गवाक्षमार्गेण प्रविष्टान् शशिनः करान् सा जानाति
यत एतत् मदीयम अंशुकम वर्तते, मदीयम शुभ्रम वस्त्रम वर्तते, अंशुकम शुक्ल वस्त्रे स्यात् वस्त्रमात्रोत्तरीययोः। अंशुक शब्दस्य अर्थः शुक्लवस्त्रं भवति, केवलं वस्त्रं भवति, उत्तरीयं च भवति, किन्तु अत्र अंशुक शब्देन शुक्लवस्त्रं ग्राह्यं। शशिनः किरणाः ये तस्याः तल्पे पतन्ति, तत्पतत्सु शशिकिरणेषु अंशुकस्य स्वकीयस्य विस्रस्तस्य शुभ्रवस्त्रस्य बुद्ध्या कान्ता या वर्तते, वनिता या वर्तते, सा गृह्णाति, हरति, आहरति, गृह्णाति। रतान्ते रतस्य रतिक्रीडायाः अन्ते वनितायपि नायिका काचन अपि तल्पस्थान तल्पे शय्यायां स्थितान् शशिनः करान् अंशुकमिति बुद्ध्या हरति, कि अनेन स्वकीयानि अंगानि अहम आच्छादयामि इति बुद्ध्या आहर्तुम इच्छति। करी विषमिति बुद्ध्या शशिनः करान् संगृह्णाति, यद्यपि स्पर्शाभावः तथापि करोति। एवं अत्र प्राकर्णिकाः सन्ति शशिनः कराः, चन्द्रस्य किरणाः प्रस्तुत पदार्थाः सन्ति, यतो हि चन्द्रस्यैव वर्णनं पूर्णिमायाः एव वर्णनं प्रस्तुतं वर्तते। अतः चन्द्रकराः प्रस्तुताः सन्ति। एषां प्रस्तुतानां चन्द्रकराणां तुल्याः अथवा येभिः चन्द्रकरैः तुल्याः अन्ये पदार्थाः सन्ति। दुग्धं, विषं, अंशुकं च। तर्हि दुग्ध विषांशुक पदार्थाः अप्रस्तुताः सन्ति। एभिः अप्रस्तुतैः पदार्थैः तुल्याः सन्ति यत्र शशिकराः चन्द्रकराः तुल्याः सन्ति। येषां चन्द्रकराणां दर्शने सति तेषु चन्द्रकरेषु अन्यस्य संवित् भवति, अर्थात अन्येषाम् अप्राकरणिकानां पयोविषांशुकानां ज्ञानं भवति। एवं पयोभिन्नेषु शशिकिरणेषु पयोबुद्धिः, विषभिन्नेषु शशिकिरणेषु विषबुद्धिः, अंशुकभिन्नेषु शशिकिरणेषु अंशुकबुद्धिः अत्र वर्णिता। अतः अतस्मिन् तद्वद्बुद्धिरूपा अत्र भ्रान्तिः वर्तते। एषा भ्रान्तिः कविना कल्पिता वर्तते,
वस्तुतः लोक व्यवहारे एवं न दृश्यते न काचिदपि वनिता चंद्रकरान अंशुकम मत्वा स्वांग प्रच्छादनाय तान आहरति एवं करियपि एवं न करोति अत्र कवि प्रतिभोल्लासिता ऐसा भ्रांति ही वर्तते। एवं भ्रांति मतः अलंकारस्य निष्कर्षः जातः यत् तत्तुल्यस्य दर्शने सति तेन अप्राकर्णिकेन अर्थेन तुल्यस्य अर्थात प्राकर्णिकस्य अर्थस्य दर्शने जाते अन्यस्य तस्मिन् प्राकर्णिके अर्थे अप्राकर्णिकस्य या संवित् अन्यस्य यत् संवेदनं ज्ञानं स भ्रांतिमान इति उक्तम्। अत्र कथयति कि शशिनः कराः पयः शशिनः कराः विषम् इति रीत्या यत्र रूपकालंकारः कथं न स्वीकर्तुं शक्यते अथवा निगिर्याध्यवसान रूपातिशयोक्ति कथं न स्वीकर्तुं शक्यते तर्हि उच्यते रूपकं यत्र भवति प्रथमा सयोक्तिः यत्र भवति तत्र वस्तुतः भ्रमः न भवति तत्र आहार्यात्मकं ज्ञानं भवति बाधकालिकेच्छाजन्यं ज्ञानं भवति जानन्नेव कश्चित् यत् चंद्रः भिन्नः वर्तते मुखं भिन्नं वर्तते तदापि जानाति कि चंद्राभिन्नं मुखम् इति। एवं मुखस्य भिन्नत्वेन ज्ञाने सत्यपि अतिशयोक्त्यलंकारे मुखम् एव चंद्र शब्देन निर्दिशति अस्मिन् प्रासाद शिखरे चंद्राः सन्ति इति। तो प्रथमा रूपके न च एवं रूपकं प्रथमा सयोक्ति वा तत्र वस्तुतः भ्रमस्य अभावात्। यह च अर्थानुगमेन संज्ञायाः प्रवृत्ति भवति अर्थात अर्थ भ्रांति रूपः अर्थः यत्र अनुगतः वर्तते अतः भ्रान्तेः एव अत्र अलंकारत्वं वर्तते न तो आहार्यात्मकं ज्ञानं वर्तते यथा रूपके भवति अथवा निगिर्याध्यवसान रूपायाम अतिशयोक्तो भवति। एवं अद्य अलंकारद्वयं विचारितं तत्र सदृश पदार्थ ज्ञान प्रबुद्ध संस्कार जन्याया स्मृति सा स्मरणालंकारः एवं अत्रापि सदृश ज्ञानं प्रकृतं यत् भवति अप्रकृतं यत् भवति तयोः सादृश्यम् अपेक्षितम्। अतएव उक्तं तत्तुल्य दर्शने एवं यत्र भ्रांतिः उन्मादादिना वर्ण्यते उन्मादावस्थायां कस्यचित् भ्रांतिः कस्याश्चित् विरहिण्या वा वर्ण्यते तस्सा भ्रांतिः अलंकारः नास्ति अपितु सा भ्रांतिः भ्रमः व्यभिचारी भाव रूपः वर्तते। एवं अनयोः अलंकारयोः येषु अलंकारेषु संदेहालंकारे भ्रांतिमति एवं च स्मरणे अलंकारे सादृश्य प्रयोज्यत्वम् आवश्यकम् सादृश्य प्रयोज्यत्वाभावे सादृश्यस्य कारणत्वाभावे संस्कार प्रबोधकत्वाभावे न अलंकारत्वम् संस्कारः यत्र
सदृश पदार्थ ज्ञानेन प्रबुध्यते। एवं अद्य एतावत्।